यथेष्टं वस्तूनि समाहृत्य सः व्यवसायार्थं व्यापारार्थं निर्गतः इति कथा। तत्र तेन सह तस्य वस्तूनि नेतुं तेन सह गृहे एव वर्धितौ द्वौ वृषभौ। तत्र तौ वृषभौ द्वौ स्वीकृत्य सः ततः निर्गतवान्। तस्य एकस्य नाम आसीत् सञ्जीवकः, अपरस्य नाम आसीत् नन्तकः। यमुनातटे प्रवासमध्ये सञ्जीवकः तत्र वस्तुतः यमुनातले पङ्गे निमग्नः तत्रैव पतितः, तत्र युगात् भिन्नः जातः। तर्हि दिनत्रयं सः सञ्जीवकस्य शुश्रूषां कृत्वा तत्र स्थितवान् वर्धमानकः। अन्ततो गत्वा सज्जनानां तत्र तैः सह ये सन्ति तेषाम् उपदेशं स्वीकृत्य तत्र द्वित्रिजनान् स्थापयित्वा सार्थवाहकसङ्घम् अग्रे गतम्। तत्र ये स्थिताः ते वस्तुतः भीताः जाताः, तत्र हिंस्रजन्तवः सन्ति इति कृत्वा ते तं वृषभं तत्रैव त्यक्त्वा ते तत्र गत्वा उक्तवन्तः सञ्जीवकः मृतः। सञ्जीवकः मृतः इति कृत्वा तस्य अन्त्यशुश्रूषा अन्त्यपूजादिकं सः मरणोपरान्ताः सः वर्धमानकेन कृता। तर्हि तदनन्तरं पुनः सः परन्तु न मृतः आसीत् सञ्जीवकः। सञ्जीवकः यमुनातटे सम्यक् एव अभवत्। तस्य दिनद्वयानन्तरं सः ततः उत्थितः, भगवता रक्षितः सः तत्रत्य फलं तत्रत्य तृणादिकं खादित्वा सः वर्धितवीर्यः जातः। इदानीम् उत्तमः शक्तिमान् वृषभः जातः। तस्य नर्दनं श्रुत्वा तत्र सिंहोऽपि भीतः जातः। तर्हि तस्मिन् वने कश्चन पिङ्गलगो नाम सिंहः तत्र यदा जलं पातुं यमुनातटं प्रति आगतः, तर्हि तस्मिन् सन्दर्भे एतस्य ध्वनिं श्रुत्वा सः भीतः जातः। सः राजा आसीत्। सः तत्र मण्डलं कृत्वा चतुर्मण्डलावस्थानं कृत्वा तत्र स्थितः इति वयं दृष्टवन्तः। तस्य द्वौ मन्त्रिपुत्रौ करटकदमनकौ इति। वस्तुतः इदानीं तद् स्थाने न स्तः, स्थानात् निष्कासितौ तौ द्वौ तेषां पूर्वकृत केनापि कारणेन। ते इदानीं वस्तुतः तौ द्वौ इदानीं तेषां तत्र राज्ञः सेवायां न सन्ति, न स्तः। ते रन्ध्रान्वेषणौ कथञ्चित् तत्र प्रवेष्टुं पुनः राज्यसभां प्रवेष्टुं प्रयतमानौ स्तः। तर्हि कर्णाटकदमनकौ वस्तुतः बुद्धिमन्तौ। तत् तेषां पितृपितामहादयः एते सर्वे पिङ्गळकस्य मन्त्रिणः। तेन कारणेन ते परम्परया बुद्धिमन्तः, परन्तु केनापि कारणेन बहिर्गतवन्तौ। तर्हि तौ द्वौ शृगालौ एतत् ज्ञातवन्तौ इदानीं पिङ्गळकस्य काचित् समस्या जाता अस्ति, तस्य कञ्चित् दुःखम् आपतितमस्ति इति तौ द्वौ ज्ञातवन्तौ। तौ रन्ध्रान्वेषणौ तयोः इदानीं परस्पर सम्भाषणेन सह वयं गतवर्गे गतवर्गः अस्माकं समाप्तः आसीत्। तत्र विषयः आसीत्, तत्र दमनकः कर्णकदमनकयोः द्वयोः सम्भाषणम् आसीत्। इदानीम् अस्माकं पिङ्गळकस्य राज्ञः समस्या अस्ति, तत्र वयं किमपि कर्तुं प्रयतामहे इति। तत्र एतत् श्रुत्वा कर्णकः वदति, भद्र किम् आवयोः अनेन व्यापारेण इति। तत्र सः एकम् अपरम् एवं अपरेण सह एवं वार्तां करोति। तर्हि अस्माकं किमस्ति, एतेन तत्र तस्य दुःखं भवति चेत् इति अस्माकं कार्यं तु चलति एव यदि सः वदति। तर्हि तत् श्रुत्वा एतद् दमनकः वदति, पश्यतु इतः अस्माकम् इदानीम् आरम्भः भवति। तत् किं भवान् आहारार्थी केवलमेव तन्न युक्तम्। अरे जीवनं नाम केवलम् आहारः एव भवति वा? बहवः सन्ति समाजे केवलम् आहारप्रियाः भवन्ति। यदा तदेव जीवनं वा? केवलम् आहरणमेव जीवनं वा? तन्न युक्तम् इति दमनकः वदति। पश्यतु, अहं पुनरेकवारं भवतां पुरतः वक्तुम् इच्छामि। एतद् वस्तुतः शृगालयोः भाषणम् इति अस्ति कथायां, परन्तु शृगालयोः भाषणम् अस्ति चेदपि एतत् सर्वं मानवानां व्यवहारविषयाः अत्र प्रतिपाद्यन्ते। पूर्णं मानवानां व्यवहारः, केवलं पक्षिणां मृगाणां जन्तूनां नामानि स्वीकृत्य अत्र प्रतिपादयति।
तदनन्तरं वयम् एतमपि श्लोकं वयं पठितवन्तः अन्तिमवर्गे दृष्टवन्तः। सुहृदाम् उपकारकारणात् द्विषतामपि अपकारकारणात् नृपसंश्रय इष्यते बुधैः जठरं को न बिभर्ति केवलम् इति। एतदपि अस्माभिः चिन्तितं अस्माभिः चर्चा कृता इति अहं चिन्तयामि। तदनन्तरं किञ्च इतः वयम् अग्रे पश्यामः। एतदपि अहं उक्तवान् इति अहं स्मरामि। यस्मिन् जीवति जीवन्ति बहवः सो अत्र जीवतु वयांसि किं न कुर्वन्ति चञ्च्वा स्व उदरपूरणम् इति। तत्र एतदपि मया प्रति उक्तं तस्मिन् दिने। तदनन्तरं पुनः तत्र एवमस्ति। तदनन्तरं इतः वयम् इदानीम् आरम्भं कुर्मः। एकनिमेषः किञ्चित् अग्रिमसप्ताहे अहं मार्क् कृत्वा स्थापयामि। गतसप्ताहे अहं तद् मार्किङ्ग् कृत्वा स्थापयितुं विस्मृतवान् इति। इतः इति मन्ये। यो न आत्मना न च परेण च बन्धुवर्गे दीने एषः श्लोकः। अनन्तरम् अहं यत्र किञ्चित् श्लोकेषु किं भवति यदा यदा तमेव अर्थं पुनरपि आयाति चेत् तादृशश्लोकान् अहं त्यजामि। तत्र मुख्यश्लोकान् स्वीकृत्य अहम् अग्रे गच्छामि। समानार्थः भवति अथवा समान शेड्स् छाया भवति, तान् श्लोकान् अहं किञ्चित् पार्श्वे स्थापयामि। एतत् श्लोकान् स्वीकृत्य वयम् अग्रे गच्छामः। तर्हि तत्र यो नात्मना न च परेण च बन्धुवर्गे दीने दयां न कुरुते न च मर्त्यवर्गे किं तस्य जीवितफलं हि मनुष्यलोके काकोपि जीवति चिराय बलिं च भुङ्क्ते इति। उत्तमं सुभाषितं। पश्यतु कथमस्ति। यो न आत्मना, यः न आत्मना न च परेण च बन्धुवर्गे दीने दयां न कुरुते न च भृत्यवर्गे किं तस्य जीवितफलं हि मनुष्यलोके, किं तस्य जीवनफलं हि मनुष्यलोके काकः अपि जीवति चिराय बलिं च भुङ्क्ते इति। आशयः एवमस्ति। अस्मिन् लोके मनुष्येण स्वस्य बन्धुवर्गे मित्रवर्गे दीनेषु च अवश्यं दया करणीया। अर्थात् एवं यः न करोति ईदृशं दयापूर्णं व्यवहारं विना मनुष्येण दीर्घकालम् आहारं सेवमानेन जीवितं चेदपि किं प्रयोजनम् इति अस्ति। यः आत्मना न परेण न च बन्धुवर्गे दीने दयां न कुरुते न च मर्त्यवर्गे किं तस्य जीवितफलम्। अरे तस्य जीवितफलं किम् अस्ति? तस्य जीवितफलं किमपि नास्ति इत्याशयः। यदा तत्र जीवितफलमेव नास्ति तादृशजीवनेन कः लाभः? काकोपि जीवति। काकः तु चिरञ्जीवी अस्ति, यथेष्टं वर्षाणि जीवन्ति। किं कृत्वा? बलिं च भुङ्क्ते, बलिमपि खादति। यत्र बलिरूपेण काकः यदा बलिरूपेण प्राप्तम् आहारं भुञ्जानः दीर्घकालं जीवति च एव, परन्तु तेन जीवितेनापि किमपि प्रयोजनं नास्ति। किं वयं वदामः वा? ओ अरे सः काकः महान् उत्तमः काकः अस्ति, पश्यतु तस्य जीवनम् एवमस्ति इति कदापि वयं न वदामः। किमर्थं न? तत् स्वाभाविकं, तदेवमेवं जीवनं चलति। एतदेव जीवनं वा एकैकस्य? एतेन जीवनेन वयम् आनन्दिताः भवेम वा इति सः पृच्छति। अनन्तरं सः अपरं किञ्चित् प्रतिपादयति। अरे भवन्ति केचन जनाः एतादृशाः अल्पेन तृप्ताः भवन्ति, अत्यल्पेन तृप्ताः भवन्ति। पश्यतु तत् कीदृशाः? सुपूरा स्यात् कुनदिका सुपूरो मूषिकाञ्जलि सुसन्तुष्ट कापुरुष स्वल्पकेनापि तुष्यति इति। तत्र कथमस्ति? सुपूरा स्यात् कुनदिका सुपूरो मूषिकाञ्जलिः सुसन्तुष्ट कापुरुषः स्वल्पकेनापि तुष्यति इति। अत्यन्तं महत्वपूर्णम् एकं सुभाषितं। कथमस्ति? कुनतिका सुपूरा स्यात्, मूषिकाञ्जलिः सुपूरः स्यात्,
सुसन्तुष्टः कापुरुषः स्वल्पेनापि तुष्यति परिवर्तिनि तत्र एवमस्ति तस्य आशयः नाम किमस्ति इत्युक्ते तस्य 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 एवम् एवम् आशयः अस्ति सुपूरा नाम किमस्ति सुपूरा नाम एवम् एवम् अस्ति कुनदिका इति लघुकुल्या किं वदामः नाला इत्यादिकं वयं वदामः खलु नाला इत्यादिकं यद् भवति तद् तद् वस्तुतः किं भवति तस्य नाम अस्ति सुपूरा इति तस्य नाम अस्ति कुनदिका इति किं वदामि अत्यन्त लघु एवं क्षुद्रा नदी नदिका तद् अल्पेनापि जलेन पूर्णा भवति अल्पेन जलेन पूर्णा भवति तस्य कृते किं भवति एवं महान् प्रवाहः इत्यादि किमपि नास्ति कुनदिका अल्पेन सुपूरा स्यात् पूर्णा भवति मूषिकाञ्जलिः मूषिकस्य अञ्जलिः कियत् भवति मूषिकाञ्जलिः स्वीकुर्वन्ति तत्र पूर्णं भवितुं मूषिकः प्रसन्नः भवितुं कियत् आवश्यकं यदि पञ्चधान्याः स्थापयन्ति चेत् धान्यानि स्थापयन्ति चेत् मूषिकाञ्जलिः पूर्णा भवति तृप्तः भवति सः कापुरुषः अपि स्वल्पेन तुष्टः भवति कापुरुषः नाम मूर्खः पुरुषः अपि किं भवति तत्र मूर्खः क्षुद्रा नदिका अल्पेनापि जलेन पूर्णा भवति मूषिकस्य अञ्जलिः अत्यल्पेन धान्येनापि पूर्णः भवति एवं सामान्यतः अनुद्यमशीलाः सामान्याः किं भवति प्राप्तेन स्वल्पेनापि सन्तुष्यन्ति इति अल्पेन ते सन्तुष्यन्ति तेषां तावदेव इच्छा अस्ति इति भवति इति तत्र सुपूरा स्यात् कुनदिका सुपूरो मूषिकाञ्जलिः सुसन्तुष्टः कापुरुष स्वल्पकेनापि तुष्यति इति वस्तुतः मत्वं किञ्चित् करणीयम् इति तेषाम् इच्छा एव न भवति ते अत्यल्पेन आनन्दिताः भूत्वा अल्प प्रशंसया अल्प किं वदामः अरे भवान् यदा वयं वदामः खलु परस्परं वदामः भवान् बहु उत्तमः अस्तु धन्यः इति कृत्वा एवं जीवनं चालयन्तः बहवः भवन्ति परन्तु तेषां गणना तथा न ते कापुरुषाः इति तदनन्तरं पुनः वदति अग्रे तत्र गच्छति तत्र अग्रिमः श्लोकः अपि एतादृशः सः अपरं वदति परिवर्तिनि संसारे मृतः को वा न जायते जातस्तु गण्यते सो अत्र यस्पुरे च श्रियाधिकः इति परिवर्तिनि संसारे किं भवति मृतः को वा न जायते अरे अयं संसारः कीदृशः अस्ति परिवर्तिनि संसारे सति सप्तमी प्रयोगः परिवर्तिनि संसारे संसारः परिवर्तनशीलः भवति परिवर्तिनि संसारे किमस्ति मृतः कः वा न जायते अयं संसारः नित्यं परिवर्तमानः अस्ति अत्र जातः सर्वः अपि म्रियते सर्वे म्रियन्ते तत्र कोऽपि वा चिरः न तिष्ठति सर्वेपि म्रियन्ते जातः सर्वः अपि म्रियते मृतः सर्वः अपि पुनः जायते च एतत् पश्यतु परिवर्तनि संसारे मृतः को वा न जायते अर्थात् सर्वे मरणमपि प्राप्नुवन्ति अनन्तरं पुनः जन्मापि प्राप्नुवन्ति एतत् जननमरणचक्रं तु चलत्येव तत्र भेदः नास्ति इति भगवद्गीतायाः जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च इति श्लोकं स्मरतु अस्मिन् सन्दर्भे जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च इति तत्र भगवद्गीतायाः श्लोकः एतादृश अर्थे भवति तत्र परिवर्तिनि संसारे मृतः को वा न जायते जातस्तु गण्यते सः अत्र सः तु जातः गण्यते अत्र यः च श्रिया अधिकः स्फुरेत् तस्यैव गणना भवति कस्य जातस्य तस्यैव गणना भवति अत्र यः श्रिया अधिकः स्फुरेत् अर्थात ऐश्वर्येण जातः संपत्त्या च यः शोभते श्रेयसा संपत्त्या च यः शोभते स एव वस्तुतः गणनीयः भवति स एव गण्यः भवति अग्रे सर्वेपि जाताः अन्ये सर्वेपि जाताः अपि अजाताः
इत्येव परिगणयितुं योग्याः इत्यर्थः। जाताः इत्युक्ते कोऽपि लाभः नास्ति, ते जाताः म्रियन्ते, एवं जननमरणचक्रं चलति। यः उत्तमं कार्यं करोति स एव गणनीयः भवति, स एव चिरं जीवति इति तत्र तस्य आशयः। एवं तयोः सम्भाषणम् अग्रे अग्रे चलति। तत्र अहं किञ्चित् इदानीम् अग्रे गच्छामि। इदानीं समानार्थक श्लोकान् अहं किञ्चित् अग्रे अग्रे त्यजामि। एतदपि श्लोकं वदामि, पश्यतु। तत्र एवमस्ति, जातस्य नदीतीरे तस्यापि तृणस्य जन्म साफल्यं यत् सलिलमज्जनाकुल जनहस्तालम्बनं भवति इति। पश्यतु, कदापि जन्म साफल्यम् इति कथञ्चिदपि भवति। कथं? जातस्य नदीतीरे तस्यापि तृणस्य जन्म साफल्यं यत् सलिलमज्जनाकुल जनहस्तालम्बनं भवति इति। नदीतीरे जातस्य तृणस्य तस्यापि जन्म साफल्यमस्ति इति। वयं पश्यामः, सर्वे आत्मानं दुर्बलं चिन्तयन्ति बहुशः, तथा नास्ति। कः कदा समाजोपयोगी भवति इति वस्तुतः वयं वक्तुं न शक्नुमः इति एतस्य आशयः। कश्चन तृणविशेषः नदीतीरे जातः, तस्य किम् अस्ति? एकतृणस्य किं कार्यमस्ति? तत्र किमपि नास्ति, परन्तु कस्यापि तस्यापि जन्म साफल्यं भवति कदाचित्। कथम् इत्युक्ते किं भवति? नदीतीरे जातस्य तृणस्य तस्यापि जन्म साफल्यं। जन्म साफल्यं भवति यत् सलिलमज्जनाकुल जनहस्तालम्बनं भवति। सलिलमज्जनाकुलः, सलिले कोऽपि पतितः जले, सः प्लवनं न जानाति, आकुलः जातः, तादृशः जनः, तस्य कदाचित् तत् तृणं हस्तालम्बनं भवति। तस्य तृणस्य किं भवति? हस्तालम्बनं भवति। इत्युक्ते तस्य हस्तालम्बनम् एवं जनानाम् उपकारकत्वं भवति इति। एवं जनानाम् उपकारकत्वं गतस्य तृणस्यापि जन्म सबलं भवति इति। तेन केनापि एवं न चिन्तनीयम्। अर्थात् अरे अहं किं कर्तुं शक्नोमि, अहं बहु किं दुर्बलः अस्मि खलु, वदन्ति मया किं शक्यते। अरे तथा नास्ति। कदा कुत्र अस्माकं प्रयोजनं भवति इति वयं वक्तुं न शक्नुमः। वयं वक्तुं न शक्नुमः कुत्र अस्माकं कार्यं भवति इति। तदर्थमेव तृणस्य उदाहरणं दत्तं। तृणमस्ति खलु, किं कार्यं? तथा नास्ति, तस्यापि जन्म साफल्यं भवति इति। यत् सलिलमज्जनाकुल जनहस्तालम्बनं भवति इति उक्तं। पश्यतु, जातस्य नदीतीरे तस्यापि तृणस्य जन्म साफल्यं यत् सलिलमज्जनाकुल जनहस्तालम्बनं भवति इति उक्तम्। तदनन्तरम् अग्रे सः गच्छति, एतयोः सम्भाषणम् अग्रे गच्छति। तदनन्तरं सः वदति किं जातस्य तदपि एतं वयं त्यजामः, एतं श्लोकं त्यजामः। किञ्चित् अग्रे अहं गच्छामि। समानार्थाः श्लोकाः भवन्ति। एतत् पश्यामः, अप्रकटीकृतशक्तिशक्तोऽपि जनस्तिरस्क्रियां लभते निवसन्नन्तर्दारुणि लङ्घ्यो वह्निर्तुज्ज्वलितः इति। एषः अपरं वदति, अरे अप्रकटीकृतशक्तिशक्तोऽपि जनः तिरस्क्रियां लभते। किं वदति तत्र? निवसन्नन्तर्दारुणि लङ्घ्यो वह्निः न तु ज्वलितः इति। अरे शक्तिः अस्ति चेदपि सः शक्तिः यदि अप्रकटीकृतः भवति, शक्तिः अस्ति अर्थात् उत्तमा शक्तिः अस्ति, परन्तु शक्तः अपि जनः अप्रकटीकृतशक्तिः तिरस्क्रियां लभते, अर्थात् तं तिरस्करोति। तत्र किमस्ति? समर्थोऽपि जनः यदि स्वस्य सामर्थ्यं न प्रकाशयति तर्हि सः तिरस्कारमेव प्राप्नोति।
तदेव वदति शक्तोपि शक्तोपि किं भवति अप्रकटीकृतशक्तिः अप्रकटीकृतशक्तिः इत्युक्ते का अर्थः स्वस्य सामर्थ्यं यः न प्रकाशयति स्वस्य सामर्थ्यं यः न प्रकाशयति सः कः सः अप्रकटीकृतशक्तिः इति तर्हि तादृशः तिरस्कारमेव प्राप्नोति कथमिति उदाहरणं वदति तत्र अरणिः इति अस्ति काष्ठे काष्ठे अग्निः भवति शमीवृक्षः अस्ति शमीवृक्षं भवन्तः जानन्ति शमीवृक्षस्य काष्ठं स्वीकृत्य यज्ञकुण्डे अग्निज्वालनार्थम् उपयोगं करोति तर्हि अरणे इत्यस्य काष्ठस्य मन्थनं कृत्वा तद् वस्तुतः ततः अग्निः ज्वलति यज्ञकुण्डे मैचिस् यद् अग्निपेटिकाम् उपयुज्य न करोति तत्र अरणी एतद् उपयुज्य करोति तर्हि तत्र वस्तुतः शमी इति अग्निगर्भा इत्युच्यते शमीवृक्षस्य काष्ठम् अग्निगर्भा इत्युच्यते परन्तु किमस्ति अप्रकटीकृत अस्ति तत् अर्थात् तत्र अग्निः अस्ति परन्तु तद् अन्तः अस्ति इति कृत्वा शमीवृक्षस्य काष्ठं स्वीकृत्य हस्ते स्वीकृत्य जनाः गच्छन्ति किमर्थम् अग्निः प्रकटः नास्ति यदि प्रकटः अग्निः भवति तं लङ्घयितुं न शक्नोति तदा हस्तं स्थापयितुं न शक्नोति किञ्चित् भयम् अनुभवति तदेव किं भवति यस्य शक्तिः सामर्थ्यं न प्रकाशयति तस्य तु तिरस्कारः एव भवति समाजे अनन्तरं यस्य तद् उदाहरणं वदति दारुणी वह्निः निवसन्नपि अन्तः दारुणी निवसन्नपि किं भवति वह्निः निवसन्नपि न तु ज्वलितः चेत् किं भवति तस्य तत्र किं भवति दारुणी अन्तः निवसन् वह्निः लङ्घ्यः भवति न तु ज्वलितः तं हस्ते स्वीकृत्य गच्छन्ति जनाः किमर्थम् इत्युक्ते न ज्वलति इति किन्तु यदि सः ज्वलन् भवति तर्हि किञ्चित् भयम् अनुभवति तं लङ्घयितुमेव जनाः पुनः अग्रे न गच्छन्ति इति आशयः तेन कारणेन सर्वदा शक्तेः सामर्थ्यस्य प्रकाशनं तु करणीयमेव इति आशयः अस्तु तर्हि करटकः दमनकं प्रति वदति अरे अस्तु एतयोः संवादः बहु महत्त्वपूर्णः करटकः वदति अरे एतत् समाजे एतादृशाः बहवः भवन्ति वयं संस्कृतकार्यार्थं गन्तुं किमपि कर्तुं गच्छामः चेदपि एवमेव वदति अरे आवां दो किं करवावहे आवां तु अप्रधानो किम् अहमेक सामान्यविद्यालयस्य शिक्षिका अहमेक सामान्यविद्यालयस्य शिक्षकः अहं किं करवाणि इति वदन्ति तादृशः करटकः तेषां प्रतिनिधिः अस्ति पश्यतु करटकः किं वदति आवां तावत् अप्रधानौ तावत् तत् किम् आवयोः अनेन व्यापारेण अरे एतादृश व्यापारेण अस्माकं किमस्ति वयम् उद्योगं प्राप्तवन्तः जीवनं कुर्मः किमर्थम् अन्यत्र गत्वा वृथा शिरः स्थापयामः स्वस्वगृहे आनन्देन भोजनं कृत्वा जीवामः इति आधुनिकपरिप्रेक्ष्ये करटकः तदेव वदति आवां तावत् अप्रधानौ अस्माकं किं कार्यमस्ति आवां तावत् अप्रधानौ तत् किम् आवयोः अनेन व्यापारेण इति वदति तदा सः वदति तस्य कृतेपि तस्य प्रमाणमस्ति सः तत्र किं वदति अग्रिमश्लोकं पश्यतु सः तस्य प्रमाणं करोति अपृष्टो अत्र अप्रधानो यो व्रते राज्ञः पुरकुधी न केवलमसम्मानं लभते च विडम्बनम् इति तस्यापि समर्थनं करोति पश्यतु अकार्यार्थमपि समर्थनमस्ति एतदेव नीतिशास्त्रमिति नीतिशास्त्रे उभयदापि भवति पश्यतु अपृष्टोऽत्र प्रधानो यो व्रते राज्ञः पुरकुधी न केवलमसम्मानं लभते च विडम्बनम् इति वदति सः इत्युक्ते करटकः वदति आवां तावत् अप्रधानौ तत् किम् आवयोः अनेन व्यापारेण उक्तं च अपृष्टः अत्र अप्रधानः यः ब्रूते राज्ञः पुरः कुधी न केवलम् असम्मानं लभते च विडम्बनम् इति वदति सः वदति किं वदति वचः तत्र प्रयोक्तव्यं यत्र उक्तं लभते फलम् इति आशयः वचः तत्र प्रयोक्तव्यं यत्र उक्तं फलं लभते
अत्र अपृष्टः तत्र यत्र उक्तं फलं लभते तत्र वचः प्रयोक्तव्यम् अन्यथा किं भवति तत्र अपृष्टः यदा अपृष्टः अत्र अप्रधानः यः वचः प्रयोक्तव्यं स्थायी भवति च अत्यन्तम् अन्यथा किं भवति न केवलम् असम्मानं लभते विडम्बनमपि भवति इति अपृष्टः अत्र अप्रधानः यो ब्रूते राज्ञः पुरः कुधिः तत्र किमस्ति किं भवति तत्र दुर्बुद्धि तत्र गत्वा किं भवति कदाचित् विडम्बनमपि भवितुमर्हति अर्थात् उपहासपात्रमपि वयं भवेम इति सः असम्मानं तु न केवलम् असम्मानं कुधिः यदा यदा कुञ्चित् एवं कृत्वा यः अप्रधानः अस्ति सः राज्ञा अपृष्टः किमपि न वदेत् इति आशयः यदि वदति तर्हि सः दुर्बुद्धिः न केवलम् अगौरवं प्राप्नोति सः कुधिः इत्युक्ते दुर्बुद्धिः इत्यर्थः कुधिः दुर्बुद्धिः केवलम् असम्मानं न प्राप्नोति कदाचित् उपहासपात्रतामपि प्राप्नोति इति अनन्तरं तस्य विपरीतं वदति वचस्तत्र प्रयोक्तव्यं यत्रोक्तं लभते फलं स्थायी भवति च अत्यन्तं रागः शुक्लपटे यथा इति वदति कुत्र वक्तव्यम् इति वदति वचस्तत्र प्रयोक्तव्यं यत्रोक्तं लभते फलं स्थायी भवति च अत्यन्तं रागः शुक्लपटे यथा तस्य किमस्ति तस्य यत्र उक्तं फलं लभते तत्र वचः प्रयोक्तव्यम् इति अन्वयः यत्र उक्तं फलं लभते तत्र वचः प्रयोक्तव्यः इति अनन्तरं किं भवति यथा शुक्लपटे रागः इव अत्यन्तं स्थायी भवति उक्तं तत्र किमस्ति तत्र उदाहरणं वदति उपमां वदति शुक्लपटे रागः इव यत्र रागः नाम वर्णः रागः नाम कलर् वर्णः शुक्लपटे वर्णः क्रियते वर्णेन वर्णलेपनं क्रियते तद् द्रष्टुं शक्नोति कृष्णफलके वर्णलेपनं करोति चेत् किमपि द्रष्टुं न शक्नोति तद्वद् यत्र लाभः अस्ति तत्र करणीयं यत्र लाभः नास्ति तत्र न करणीयं कथं तत्र उदाहरणं तत्र यथा श्वेतवर्णे वस्त्रे प्रयुक्तः वर्णः चिरं तिष्ठति अन्यत्र नाम वर्णे वस्त्रे प्रयुक्तः चेत् तद् विशेषपरिणामं न जनयति इत्यर्थः अर्थात् केवलं वृथा श्रमः परन्तु तेन कोऽपि लाभः न भवति इति तस्य आशयः तर्हि वचस्तत्र प्रयोक्तव्यं यत्रोक्तं लभते फलं स्थायी भवति च अत्यन्तं रागः शुक्लपटे यथा इति तो दमनकः वदति दमनकः भवान् किं वदति भवान् किञ्चित् मूर्खतां वदति मामैवं वद इति सः वदति भवान् एवं न वदतु एवं न वक्तव्यम् एतद् योग्यं नास्ति मामैवं वद इति अर्थात् भवतः योग्यं नास्ति माम एवं मा वद इति उक्तवान् तत्र कथमस्ति सः तस्य समर्थनं करोति इदानीम् अस्माभिः तत्र गन्तव्यं पिङ्गळकस्य समीपं तत्र गत्वा अस्माभिः चक्षुप्रवेशः करणीयः एव इत्यस्य समर्थनं सः करोति पूर्वमुक्तं सः समर्थनं कृतवान् एषः तस्य विप्रतिपत्तिं दर्शितवान् इदानीं पुनः दमनकः तस्य पक्षस्य उपस्थापनं करोति मण्डनं करोति अप्रधानस्य प्रधानोऽप्यप्रधानः स्यात् यदि सेवा विवर्जितः इदानीन्तनकाले भवन्तः एतत् द्रष्टुं शक्नुवन्ति तत्र इदानीन्तनकाले भवन्तः एतत् तु सर्वत्र द्रष्टुं शक्नोति कथम् इत्युक्ते पश्यतु अप्रधानः स्यात् सेवदे यदि पार्थिवम् इति यदि पार्थिवम् अप्रधानः प्रधानः स्यात् कदा यदि पार्थिवं सेवते यदि पार्थिवं सेवते तर्हि अप्रधानः प्रधानः स्यात् भवन्तः कुत्रापि गत्वा एम्एल्ए मन्त्री इत्यादि जनान् पश्यतु तैः सह सेवारताः केचन भवन्ति ते सर्वे पूजापात्राणि भवन्ति समाजे किमर्थम् इत्युक्ते ते पार्थिवं पूजयन्ति ते पार्थिवं भवन्ति अर्थात् नेतारः तादृशजनाः तेषां सेवां ये कुर्वन्ति ते अपि प्रधानः स्यात् ते वस्तुतः अप्रधानाः भवन्ति परन्तु ते अपि प्रधानाः भवन्ति तदेव पश्यतु यदि पार्थिवं सेवते अप्रधानः प्रधानः स्यात् अप्रधानः प्रधानः स्यात्
अनन्तरं कथं वदति यदि सेवा विवर्जितः तर्हि प्रधानः अपि अप्रधानः स्यात्। कश्चन पोलीस् इन्स्पेक्टर् भवति, सः सेवाकाले बहु प्रधानः भवति, सः एकवारं सेवानिवृत्तः भवति, द्वितीयदिवसानन्तरं तं कोऽपि न गणयति। पश्यतु, तदेव पञ्चतन्त्रे उक्तं, सेवा यदि सेवा विवर्जितः, यदि सेवा विवर्जितः, यदा राजसेवां परित्यजति पुनः तं कोऽपि न गणयति, तं कोऽपि न गणयति इति। तत्र तत्र पश्यतु, एवमेवं भवन्ति। तदेव यदि प्रधानोऽपि अप्रधानः स्यात्, प्रधानोऽपि अप्रधानः स्यात्, यदि सेवा विवर्जितः, यदि तस्य सेवा नास्ति, स्थानात् निर्गच्छति, तर्हि तस्य